ॐ नमो भगवते वासुदेवाय। नारद उवाच। पौरोहित्याय भगवान् वृतः काव्यः किलासुरैः षण्डामर्कौ सुतौ तस्य दैत्यराजगृहान्तिके। तौ राज्ञा प्रापितं बालं प्रह्रादन्नयकोविदम् पाठयामासतुः पाठ्यानन्यांश्चासुरबालकान्। यत्तत्र गुरुणा प्रोक्तं शुश्रुवेनुपपाठ च न साधु मनसा मेने स्वपरा सद्ग्रहाश्रयम्। एकदासुरराट्पुत्रमङ्कमारोप्य पाण्डव पप्रच्छ कथ्यतां वत्स मन्यते साधु यद्भवान्। प्रह्राद उवाच। तत्साधु मन्ये सुरवर्यदेहिनां सदा समुद्विग्नधियामसद्ग्रहात् हित्वात्मपातं गृहमन्धकोपं वनं गतो यद्धरिमाश्रयेत। नारद उवाच। श्रुत्वा पुत्रगिरो दैत्यः परपक्षसमाहिताः जहास बुद्धिर्बालानां भिद्यते परबुद्धिभिः। सम्यग्विधार्यतां बालो गुरुगेहे द्विजातिभिः विष्णुपक्षैः प्रतिच्छन्नैर्न भिद्येतास्य धीर्यथा। गृहमानीतमाहूय प्रह्रादं दैत्ययाजकाः प्रशस्य श्लक्ष्णया वाचा समपृच्छन्त सामभिः। वत्स प्रह्राद भद्रन्ते सत्यं कथय मामृषा बालानतिकुतस्तुभ्यमेष बुद्धिविपर्ययः। बुद्धिभेदः परकृत उताहो ते स्वतो भवत् भण्यतां श्रोतुकामानां गुरूणां कुलनन्दन। प्रह्राद उवाच। स्वः परश्चेत्यसद्ग्राहः पुंसां यन्मायया कृतः विमोहितधियान् दृष्टस्तस्मै भगवते नमः। स यदानुव्रतः पुंसां पशुबुद्धिर्विभिद्यते अन्य एष तथान्योऽहमिति भेदगता सती। स एष आत्मा स्वपरेत्यबुद्धिभिर्दुरत्ययानुक्रमणो निरूप्यते। मुह्यन्ति यद्वर्त्मनि वेदवादिनो ब्रह्मादयो ह्येष भिनत्ति मे मतिम्। यथा भ्राम्यत्ययो ब्रह्मन् स्वयमाकर्षसन्निधौ तथा मे भिद्यते चेतश्चक्रपाणेर्यदृच्छया। नारद उवाच। एतावद्ब्राह्मणायोक्त्वा विरराम महामतिः तन्निर्भर्त्स्याथ कुपितः स दीनो राजसेवकः। आनीयतामरेवेत्रमस्माकमयशस्करः कुलाङ्गारस्य दुर्बुद्धेश्चतुर्थोऽस्योदितोदमः। दैतेयचन्दनवने जातोऽयं कण्टकद्रुमः यन्मूलोन्मूलपरशोर्विष्णोर्नालायितोर्भगः। इति तं विविधोपायैर्भीषयं स्तर्जनादिभिः प्रह्रादं ग्राहयामास त्रिवर्गस्योपपादनम्। तत एनं गुरुर्ज्ञात्वा ज्ञातज्ञेयचतुष्टयम् दैत्येन्द्रं दर्शयामास मातृमृष्टमलङ्कृतम्। पादयोः पतितं बालं प्रतिनन्द्याशिषासुरः परिष्वज्य चिरन्दोर्भ्यां परमामापनिर्वृतिम्। आरोप्याङ्कमवघ्राय मूर्धन्यश्रुकलाम्बुभिः आसिञ्चन् विकसद्वक्त्रमिदमाह युधिष्ठिर। हिरण्यकशिपुरुवाच। प्रह्रादानूच्यतान्तातस्वधीतं किञ्चिदुत्तमम् कालेनैतावतायुष्मन् यदशिक्षद्गुरोर्भवान्। प्रह्राद उवाच। श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यमात्मनिवेदनम्। इति पुंसार्पिता विष्णो भक्तिश्चेन्नवलक्षणा क्रियते भगवत्यद्धा तन्मन्येधीतमुत्तमम्। निशम्यैतत्सुतवचो हिरण्यकशिपुस्तदा गुरुपुत्रमुवाचेदं रुषा प्रस्फुरिताधरः। ब्रह्मबन्धो किमेतत्ते विपक्षं श्रयता सता असारं ग्राहितो बालो मामनादृत्य दुर्मते। सन्ति ह्यसाधवो लोके दुर्मैत्राश्छद्मवेषिणः तेषामुदेत्यघङ्काले रोगः पातकिनामिव। गुरुपुत्र उवाच न मत्प्रणीतं न परप्रणीतं सुतो वदत्येष तवेन्द्रशत्रो। नैसर्गिकीयं मतिरस्य राजन्नियच्छ मन्युं कददास्ममानः। नारद उवाच गुरुणैवं प्रतिप्रोक्तो भूय आहासुरः सुतम्। न चेद्गुरुमुखीयन्ते कुतो भद्रा सतीमतिः। प्रह्लाद उवाच मतिर्न कृष्णे परतस्वतो वा मिथोऽभिपद्येत गृहव्रतानाम्। अदान्तगोभिर्विशतान्तमिस्रं पुनः पुनश्चर्वितचर्वणानाम्। न ते विदुस्वार्थगतिं हि विष्णुं दुराशया ये बहिरर्थमानिनः। अन्धा यथान्धैरुपनीयमाना वाचीशतन्त्यामुरुदां निबद्धाः। नैषां मतिस्तावदुरुक्रमाङ्घ्रिं स्पृशत्यनर्थापगमो यदर्थः। महीयसां पादरजोऽभिषेकं निष्किञ्चनानान्न वृणीत यावत्। इत्युक्त्वोपरतं पुत्रं हिरण्यकशिपूरुषा अन्धीकृतात्मा स्वोत्सङ्गान्निरस्यत महीतले। आहामर्षरुषाविष्टः कषायीभूतलोचनः वध्यतामाश्वयं वध्यो निस्सारयतनैरृताः। अयं मे भ्रातृहा सोऽयं हित्वा स्वान् सुहृदोधमः। पितृव्यहन्तुर्यः पादौ विष्णोर्दासवदर्चति। विष्णोर्वा साध्वसौ किन्नु करिष्यत्यसमञ्जसः। सौहृदं दुस्त्यजं पित्रोरहाद्यः पञ्चहायनः। परोऽप्यपत्यं हितकृद्यथौषधं स्वदेहजोऽप्यामयवत्सुतो हितः। छिन्द्यात्तदङ्गं यदुतात्मनो हितं शेषं सुखं जीवति यद्विवर्जनात्। सर्वैरुपायैर्हन्तव्यः सम्भोजशयनासनैः। सुहृल्लिङ्गधरः शत्रुर्मुनेर्दुष्टमिवेन्द्रियम्। नैरृतास्ते समादिष्टा भर्त्रा वै शूलपाणयः। तिग्मदंष्ट्रकरालास्यास्तां रश्मश्रुशिरोरुहाः। न दन्तो भैरवान्नादांश्छिन्धिभिन्धीति वादिनः। आसीनं चाहनं शूलैः प्रह्लादं सर्वमर्मसु। परे ब्रह्मण्यनिर्देश्ये भगवत्यखिलात्मनि। युक्तात्मन्यफला आसन्नपुण्यस्येव सत्क्रियाः। प्रयासेपहते तस्मिन् दैत्येन्द्रः परिशङ्कितः। चकार तद्वधोपायान्निर्बन्धेन युधिष्ठिर। दिग्गजैर्दन्दशूकैश्च अभिचारावपातनैः। मायाभिः सन्निरोधैश्च गरदानैरभोजनैः। हिमवाय्वग्निसलिलैः पर्वताक्रमणैरपि। न शशाक यदा हन्तुमपापमसुरः सुतम्। चिन्तां दीर्घतमां प्राप्तस्तत्कर्तुं नाभ्यपद्यत। एष मे बह्वसाधूक्तो वधोपायाश्च निर्मिताः। तैस्तैर्द्रोहैरसद्धर्मैर्मुक्तः स्वेनैव तेजसा। वर्तमानो विदूरे वै बालोऽप्यजडधीरयम्। न विस्मरति मे नार्यं शुनश्चेप इव प्रभुः। अप्रमेयानुभावोऽयमकुतश्चिद्भयोमरः। नूनमेतद्विरोधेन मृत्युर्मे भविता न वा। इति तञ्चिन्तया किञ्चिन्म्लानश्रियमधोमुखम् षण्डामर्कावौ शनसौ विविक्त इति होचतुः। जितं त्वयैकेन जगत्त्रयं भ्रुवोर्विजृम्भणत्रस्तसमस्तधिष्ण्यपम्। न तस्य चिन्त्यन्तव नाथ चक्ष्महेन वै शिशूनां गुणदोषयोः पदम्। इमं तु पाशैर्वरुणस्य बद्ध्वा निधेहि भीतो न पलायते यथा। बुद्धिश्च पुंसो वयसार्यसेवया यावद्गुरुर्भार्गव आगमिष्यति। तथेति गुरुपुत्रोक्तमनुज्ञायेदमब्रवीत्। धर्मा ह्यस्योपदेष्टव्या राज्ञां ये गृहमेधिनाम्। धर्ममर्थं च कामं च नितरां चानुपूर्वशः। प्रह्रादायोचतो राजन् प्रश्रितावनताय च। यथा त्रिवर्गं गुरुभिरात्मने उपशिक्षितम्। न साधु मेने तच्छिक्षां द्वन्द्वारामोपवर्णिता। यदाचार्यः परावृत्तो गृहमेधीयकर्मसु वयस्यैर्बालकैस्तत्र सोपहूतः कृतक्षणैः। अथ तान् श्लक्ष्णया वाचा प्रत्याहूय महाबुधः। उवाच विद्वांस्तन्निष्ठां कृपया प्रहसन्निव। ते तु तद्गौरवात् सर्वे त्यक्तक्रीडापरिच्छदाः। बालानदूषितधियो द्वन्द्वारामेरिते हितैः। पर्युपासत राजेन्द्र तन्यस्तहृदये क्षणाः। तानाह करुणो मैत्रो महाभागवतोऽसुरः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्रादानुचरिते पञ्चमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।